अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य महाराष्ट्र छत्तीसगढ़ यात्रा अद्य प्रभृति। द्वयोः राज्ययोः अनेक परियोजनानां कुर्यात् असौ शुभारम्भम्। प्रधानमंत्री नरेन्द्र मोदी मन की बात इति कार्यक्रममाध्यमेन निज विचारान् संविभाजयेत्। मासिकस्य रेडियो इति कार्यक्रमस्य अस्ति एषा विंशत्युत्तरैकशततम श्रृङ्खला। गृहमन्त्रिणः अमितशाहस्य बिहारयात्रायाः द्वितीयं दिनम् अद्य गोपालगञ्जस्थले जनसभां सम्बोधयेत् असौ। निर्वाचनस्य च कुर्यात् शङ्खनादम्। गाजा संघर्ष विरामे मिस्र कतर देशयोः नवः प्रस्तावः हमासेन स्वीकृतः। प्रस्तावानुगुणं प्रतिसप्ताहं 5 इस्राएल बन्धकान् विमोचयिष्यति हमासः। अन्ते तावत् हिन्दू नववर्षस्य अथ चैत्र नवरात्रस्य अद्य प्रभृति प्रारम्भः। महाराष्ट्रे तावत् आचर्यते गुडी पड़वा इति पर्वविशेषः। भवद्भ्यः सर्वेभ्यः अपि हिन्दू नववर्षस्य भूरिशः शुभकामनाः। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने आकाशवाणीतः प्रसार्यमाणे मन की बात इति कार्यक्रमे देशविदेशवासिभिः समं निजविचारान् संविभाजयेत्। एतस्य मासिक रेडियो इति कार्यक्रमस्य विंशत्युत्तरैकशततम श्रृङ्खला अस्ति। एषः कार्यक्रमः आकाशवाण्याः दूरदर्शनस्य च सर्वाभ्यः वाहिनीभ्यः प्रसारितः स्यात्। तत्रैव आकाशवाणीतः हिन्दी प्रसारणस्य सद्यः अनन्तरमेव कार्यक्रमः एषः क्षेत्रीयभाषासु अपि प्रसारितः स्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः पर्यावरण संरक्षणे आयोजितस्य राष्ट्रियसम्मेलनस्य उद्घाटनं कृतवती। सा उक्तवती यत् आगामि सन्ततये स्वच्छ पर्यावरणस्य उत्तराधिकारप्रदानम् अस्माकं दायित्वम् अस्ति। पर्यावरणम् अतोपि अधिकतरं जीवन्तं कर्तुम् अस्माकं दायित्वमेव नास्ति, अपितु अस्मभ्यं समाह्वानमपि अस्ति। ये हमारे नैतिक दायित्व है कि आने वाली पीढ़ियों के लिए हम स्वच्छ पर्यावरण की विरासत प्रदान करें। इसके लिए हमें पर्यावरण के प्रति सचेत संवेदनशील जीवन शैली अपनानी होगी, ताकि पर्यावरण का संरक्षण तो हो ही, इसके अलावा उसका संवर्धन भी हो तथा पर्यावरण और अधिक जीवंत बन सके। स्वच्छ पर्यावरण की विरासत और आधुनिक विकास का समन्वय करना एक अवसर भी है और हम लोगों के सामने चुनौती भी है। तत्रैव राष्ट्रपतिना एतदपि उक्तं यत् विकासस्य भारतीयोत्तराधिकारस्य आधारः पोषणमस्ति, न तु शोषणं, संरक्षणमस्ति, न तु उन्मूलनम्। विकास की भारतीय विरासत का आधार पोषण है, शोषण नहीं, संरक्षण है, उन्मूलन नहीं। इसी विरासत के अनुरूप हम विकसित भारत की दिशा में आगे बढ़ना चाहिए। पिछले दशक के दौरान भारत ने अंतर्राष्ट्रीय समझौतों के अनुसार तय किए गए नेशनलिटी डिटरमाइंड कंट्रीब्यूशंस को समय से पहले पूरा करने की अनेक उदाहरण प्रस्तुत किए हैं। इसके लिए मैं भारत सरकार, विशेषकर पर्यावरण मंत्रालय, राज्य सरकार, सभी स्टेक होल्डर्स तथा देशवासियों की सराहना करती हूँ। केन्द्रीय गृहमन्त्री अमितशाहः बिहारयात्रायाम् अस्ति। असौ अद्य पटनानगरे भूयोपि 800 कोटिमुद्रायाः विभिन्नविकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। तत्रैव गोपालगञ्ज जनपदे गृहमन्त्री एकां विशालजनसभामपि सम्बोधयेत्। निजयात्रावधौ अमितशाहः एनडीए इत्येतस्य दलस्य उपवेशने अपि सहभागितां समाचरेत्। अत्र उपवेशने बीजेपी, जेडीयू, एलजेपी, हिन्दुस्तानी अवाम मोर्चा इत्येतेषां दलानां वरिष्ठाः नेतारः सम्मिलिताः भवेयुः।
इतः पूर्वम् अमितशाहः गतदिने पटनानगरम् उपेत्य भाजपा इति दलीये कार्यालये सांसदैः विधायकैः अथ पदाधिकारिभिः समं मन्त्रणां कृतवान्, यत्र निर्वाचनरणनीति भाजपा स्थापनादिवसम् अथ अम्बेडकर जयन्तीम् अवलम्ब्य निर्देशान् असौ प्रदत्तवान्। अवधेयं यत् भाजपा इति दलम् एप्रिल् मासस्य 6 दिनाङ्के स्वीयं स्थापनादिवसम् अथ एप्रिल् मासस्य 14 दिनाङ्के बाबासाहेब भीमराव अम्बेडकर वर्यस्य जयन्तीं महता उल्लासेन परिपालयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य नागपुरयात्रायै गच्छेत्। एतत्काले प्रधानमन्त्री राष्ट्रिय स्वयंसेवकसङ्घस्य मुख्यालये गत्वा स्वप्रथमयात्रया ऐतिह्यं साधयेत्। हिन्दुनववर्षारम्भदिने इयं प्रधानमन्त्रिणः यात्रा विशिष्टा मन्यते विज्ञैः। तत्र प्रधानमन्त्री RSS इत्येतस्य संस्थापकाय डॉक्टर केशव बलिराम हेड्गेवार् इत्येतस्मै द्वितीयाय च सरसङ्घचालकाय माधव सदाशिव गोलवकर इत्येतस्मै श्रद्धाञ्जलिम् अर्पयेत्। प्रधानमन्त्री माधवनेत्रालयस्य भवनस्य विस्तारस्य आधारशिलां तत्र स्थापयेत्। सभां च असौ सम्बोधयेत्। एतत्काले प्रधानमन्त्रिणं समेत्य संघप्रमुखः मोहन भागवत इत्यसौ उपस्थितः स्यात्। प्रधानमन्त्रिणः यात्रायै नागपुरे व्यापकरूपेण सज्जताः क्रियन्ते। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने आकाशवाणीतः प्रसार्यमाणे मन की बात इति कार्यक्रमे देशविदेशवासिभिः समं निजविचारान् संविभाजयेत्। एतस्य मासिक रेडियो इति कार्यक्रमस्य 20-उत्तरैकशततम श्रृङ्खला अस्ति। एषः कार्यक्रमः आकाशवाण्याः दूरदर्शनस्य च सर्वाभ्यः वाहिनीभ्यः प्रसारितः स्यात्। तत्रैव आकाशवाणीतः हिंदी प्रसारणस्य सद्यः अनन्तरमेव कार्यक्रमः एषः क्षेत्रीयभाषासु अपि प्रसारितः स्यात्। विदेशमन्त्रालयः म्यांमार देशे भूकम्पस्य पश्चात् ऑपरेशन ब्रह्मा इत्येतेन विशेषसाहाय्यशाकल्यं प्रापणे सन्नतः अभूत्। सर्वसम्भवसहायतायै ऑपरेशन ब्रह्मा इत्येतस्मिन् विषये विशेषपत्रकारवार्ताक्रमे विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः उक्तवान् यत् म्यांमार संकटकाले सक्रियत्वेन भारतं प्रथमसहायकत्वेन भूमिकां निभालयति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः म्यांमार देशस्य सैन्यप्रमुखेन संवादं कृत्वा सर्वसहायतायै आश्वस्तवान्। तत्रैव भारतेन सञ्चाल्यमानेन ऑपरेशन ब्रह्मा इत्येतेन अधुना यावत् भारतेन म्यांमार देशस्य भूकंप प्रभावित क्षेत्रेषु 15 टन परिमितं साहाय्यशाकल्यं प्रेषितमस्ति। भारतपक्षतः NDRF इत्येतस्य आपद्रक्षणदलानां 80 दलानि म्यांमार देशे प्रेषितानि। एतानि दलानि समस्तानि आवश्यकानि उपकरणानि नीत्वा गतानि, येन आपद्रक्षण गवेषणाभियाने सहायता लभेत। सहैव भारतपक्षतः सहायताक्रमे 18,100 चिकित्सकाः औषधविज्ञाः तत्र प्रेषणाय सन्नद्धाः क्रियन्ते। आगरातः च प्रेषयिष्यन्ते। ते प्राक् नेपीताव् इति स्थलं पश्चाच्च माण्डले इति नेष्यन्ते। अस्माकं राजदूतदूतावासस्य अन्याधिकारिभिः सार्धं नेपीताव् इत्यत्र सहायतायां संरताः। छत्तीसगढ़स्य बीजापुर जनपदस्य टेकमेटा नरसापुर इत्येतयोः वनेषु शनिवासरे आरक्षिणां माओवादी इत्येतेषां च मध्ये संघर्षः अभवत्। संघर्षावधौ लक्षरूप्यकघोषितः एकः आतङ्की सुरक्षाबलैः हतः। अवसरे ततः अस्त्राणि समेत्य विस्फोटकपदार्थाः अपि अधिकृताः। सुरक्षाबलस्य संयुक्तदलेन माओवादी विरोध्यभियाने टेकमेटा नरसापुर इत्यनयोः क्षेत्रयोः गतम् आसीत्। तदैव अयं संघर्षः अभवत्। संघर्षे हते माओवादिनि हत्यायाः, हत्याप्रयासस्य, लुण्ठनस्य, अपहरणस्य च 7 प्रकरणानि पञ्जीबद्धानि सन्ति। विदेशवार्तायां गाजा संघर्षविरामे मिस्र कतरदेशयोः नवः प्रस्तावः हमासेन स्वीकृतः अस्ति। एषा सूचना हमास प्रमुखः खलील अल हय्या इत्येषः प्रकाशितवान्।
एतं प्रस्तावानुगुणं प्रतिसप्ताहं 5 इस्रायेल् बन्धकान् हमासः विमोचयिष्यति इति अवधेयम्। चैत्रनवरात्रस्य अद्य प्रभृति प्रारम्भः भवति। भक्तिशक्तिपर्व एतत् 9 दिनानि यावत् आचर्यते। अथ प्रतिदिनं मातुः दुर्गायाः विविधस्वरूपस्य पूजनं विधीयते। अत्रावसरे भक्ताः निजगृहेषु कलशं स्थापयन्ति, यद्धि मातुः दुर्गायाः कृपाप्रतीकत्वेन सम्मान्यते। अवधेयं यत् चैत्रनवरात्रतः एव हिन्दुनववर्षस्य अपि समारम्भः भवति। तावत् चैत्रनवरात्रस्य प्रथमे दिने झण्डेवालान् मन्दिरे प्रातःकालादेव आरती समाचरिता। तत्रैव छतरपुर मन्दिरे अपि पूजनं समाचरितम्। नवरात्रस्य प्रथमे दिने देवी दुर्गायाः पूजा शैलपुत्रीत्वेन विधीयते। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।